श्रीरुद्रचण्डीस्तोत्रम् ध्यानम् रक्तवर्णान्महादेवी लसच्चन्द्रविभूषिताम् पट्टवस्त्रपरीधानाम् स्वर्णालङ्कारभूषितम् वराभयकराम् देवीम् मुण्डमाला विभूषिताम् कोटिचन्द्रसमासीनाम् वदनैशोभिताम् पराम् करालवदनाम् देवीम् किञ्चिजिह्वाञ्च लोलिताम् स्वर्णवर्णमहादेव हृदयोपरिसंस्थिताम् अक्षमालाधराम् देवीम् जपकर्मसमाहिताम् वाञ्छितार्थप्रदायिनीम् रुद्रचण्डीमहम् भजे श्रीशङ्कर उवाच चण्डिकाहृदयम् यस्य शरणम् यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डीप्रसादतः घोरचण्डी महाचण्डी चण्डमुण्डविखण्डिनी चतुर्व्र महावीर्य महादेव विभूषिता रक्तदन्तावरारोहा महिषासुरमर्धिनी तारिणी जननी दुर्गा चण्डिका चण्डविक्रमा गुह्यकाळी जगद्धात्री चण्डी च यामलोद्भवा श्मशानवासिनी देवी घोरचण्डी भयानका शिवा घोरा रुद्रचण्डी महेशी गणभूषिता जाह्नवी परमाकृष्ण महात्रिपुरसुन्दरी श्रीविद्या परमाविद्या चण्डिका वैरिमर्धिनी दुर्गा दुर्ग शिवाघोरा चण्डहस्ता प्रचण्डिका माहेशी बगलादेवी भैरवी चण्डविक्रमा प्रमथैर्भूषिता कृष्ण चामुण्डामुण्डमर्दिनी रणखण्डा चन्द्रघण्टा रणे रामवरप्रदा मारणी भद्रकाळी च शिवा घोरा भयानका विष्णुप्रिया महामाया नन्दगोपगृहोद्भवा मङ्गला जननी चण्डी महाक्रुद्धा भयङ्करी विमला भैरवी निद्रा जातिरूपा मनोहरा तृष्णा निद्राक्षुदामाया शक्तिर्मायामनोहरा तस्यै देव्यै नमो या वै सर्वरूपेण संस्थिता नमस्तस्यै नमस्तस्य इमाम् चण्डीजगद्धात्रिम् ब्राह्मणस्तु सदा पठेत् नान्यस्तु देवी पठने ब्रह्महा भवेत् यः शृणोति धरायाम् च मुच्यते सर्वपातकै ब्रह्महत्या च गोहत्या स्त्रीवधोद्भवपातकम् श्वश्रूगमनपापम् च कन्यागमनपातकम् तत्सर्वम् पातकम् दुर्गे मातुर्गमनपातकम् सुतस्त्रीगमनम् चैव यद्यत्पापम् प्रजायते परदारकृतम् पापम् जन्म पापाद् गुरुहत्यादिपातकात् मुच्यते मुच्यते देवि गुरुपत्नी सुसङ्गमात् मनसा वचसा पापम् यत्पापम् ब्रह्महिंसने मिथ्याजन्यम् च यत्पापम् तत्पापम् नश्यति क्षणात् श्रवणम् पठनम् चैव यः करोति धरातले स धन्यश्च कृतार्थश्च राजाराजादिपो भवेत् रविवारे यदा चण्डी पठेदागमसम्मताम् नवावृत्तिफलम् तस्य जायतेनात्र संशयः सोमवारे यदा चण्डी पठेद्यस्तु समाहितः सहस्रावृत्तिपाठस्य फलम् जानीहि सुव्रता कुजवारे जगद्धात्रीम् पठेदागमसम्मताम् शतावृत्तिफलम् तस्य बुदे लक्षफलम् ध्रुवम् गुरौ यदि महामाये लक्षयुग्मफलम् ध्रुवम् शुक्रे देवी जगद्धात्रि चण्डी पाठेन शाङ्करी ज्ञेयम् तुल्यफलम् दुर्गे यदि समाहितः शनिवारे जगद्धात्रि कोट्यावृत्तिफलम् ध्रुवम् अत एव महेशानि यो वै चण्डीसमभ्यसेत् स सद्यश्च कृतार्थः स्याद्राजराजादिभो भवेत् आरोग्यम् विजयम् सौख्यम् वस्त्ररत्नप्रवालकम् पठनाच्छ्रवणाच्छैव जायते नात्र संशयः धनम् धान्यम् प्रवालम् च वस्त्रम् रत्नविभूषणम् चण्डीश्रवणमात्रेण कुर्यात्सर्वम् महेश्वरी यः करिष्यत्वविज्ञाय रुद्रयामलचण्डिकाम् पापैरेत्यै समायुक्तो रौरवम् नरकम् व्रजेत् अश्रद्धया च कुर्वन्ति ते च पातकिनो नरा रौरवम् कृमिकुण्डम् शुक्रस्य कुण्डम् स्त्रीकुण्डम् यान्ति ते ह्यचिरेण वै ततः पितृगणैः सार्धम् विष्ठायाम् जायते कृमिः शृणु देवी महामाये चण्डीपाठम् करोति यः गङ्गायाम् चैव यत्पुण्यम् काश्याम् विश्वेश्वराग्रतः प्रयागे मुण्डने चैव हरिद्वारे हरेर्गृहे तस्य पुण्यम् भवेद्देवि सत्यम् दुर्गे रमे शिवे

प्रेतवद्देवि विश्वेशि भकारः प्रेतवत्सदा आरोग्यम् च जयम् पुण्यम् नाथः सुखविवर्धनम् धनम् पुत्रजरारोग्यम् कुष्ठम् गलितनाशनम् अर्धाङ्गरोगान्मुच्येत दद्रुरोगा पार्वती सत्यम् सत्यम् जगद्धात्रि महामाये शिवे शिवे चण्डे चण्डिकाव्याधिनाशिनी मन्दे दिने महेशानि विशेषफलदायिनी सर्वदुःखादिमुच्यते भक्त्या चण्डी शृणोति यः ब्राह्मणो हितकारी च पठेन्नियतमानसः मङ्गलम् मङ्गलम् ज्ञेयम् मङ्गलम् जयमङ्गलम् भवेद्धिः पुत्रपौत्रश्च कन्यादासादिभिर्युतः तत्त्वज्ञानेन निधनकाले निर्वाणमाप्नुयात् मणिदानोद्भवम् पुण्यम् तुलाहिरण्यके तथा चण्डीश्रवणमात्रेण पठनाद्ब्राह्मणोऽपि च निर्वाणमेति देवेशि महास्वस्त्ययनेहितः सर्वत्र विजयम् याति श्रवणाग्रहदोषतः मुच्यते च जगद्धात्री राजराजादिपो भवेत् महाचण्डी शिवाघोरा महाभीमा भयानका काञ्चनी कमला विद्या महारोगविमर्दिनी गुह्यचण्डी घोरचण्डी चण्डी त्रैलोक्यदुर्लभा देवानाम् दुर्लभा चण्डी रुद्रायामलसम्मता अप्रकाश्यामहादेवी प्रिया रावणमर्दिनी मत्स्यप्रिया मांसरता मत्स्यमांसबलिप्रिया मदमत्तामहानित्या भूतप्रमथसङ्गता महाभागामहाराम धान्यदा धनरत्नदा वस्त्रदा सदा विषयवर्धिनी मुक्तिदा सर्वदा चण्डी महापत्तिविनाशिनी इमां हि चण्डीं पठते मनुष्यः शृणोति भक्त्या परमां शिवस्य चण्डीम् धरण्यामतिपुण्ययुक्ताम् स वै न गच्छेत्परमन्दिरम् किल जप्यम् मनोरथम् दुर्गे तनोति धरणीतले रुद्रचण्डीप्रसादेन किम् न सिध्यति भूतले अन्यच्छ रुद्रध्येया रुद्ररूपा रुद्राणि रुद्रवल्लभा रुद्रशक्ति रुद्ररूपा रुद्राननसमन्विता शिवचण्डी महाचण्डी शिवप्रेतगणान्विता भैरवी विद्या महाविद्या च षोडशी सुन्दरी परमा पूज्य महात्रिपुरसुन्दरी गुह्यकाली भद्रकाली महाकालविमर्दिनी कृष्णातृष्णास्वरूपा सा जगन्मोहनकारिणी अतिमात्रा महालज्जा सर्वमङ्गलदायिनी घोरतन्द्री भीमरूपा भीमादेवी मनोहरा ಮಂಗಳ ಬಗಳಾ ಸಿದಿವಾ ಸ್ಮೃತಿ ಕೀರ್ತಿ ಯೋಗೀಂದ್ರೈರೇವಿ ಭಯನಕ ಮಹಾ ದೇವಿ ಭಯದುಖಿ ಚಂಡಿ ಶಕ್ತಿಹಸ್ತ ಕೌಮರಿಮದೀ ಚ ವರಾಹಸ್ಯ ಇಂದ್ರಾಣೀ ಶಕ್ರಪೂಜಿ ಮಾಹೇಶ್ವರಿ ಮಹೇಶಸ್ಯಣಿತ चामुण्डा नारसिंही च चा, नृसिंह रिपुमर्दिनी सर्वशत्रुप्रशमणि सर्वारोग्यप्रदायिनी इति सत्यम् महादेवि सत्यम् सत्यम् वदाम्यहम् नैव शोको नैव रोगो नैव दुःखम् भयम् तथा आरोग्यम् मङ्गलम् नित्यम् करोति शुभमङ्गलम् महेशानि वरारोहे ब्रवीमि सदिदम् वचः अभक्तया न दातव्यम् मम प्राणादिकम् शुभम् तव भक्त्या प्रशान्ताय शिवविष्णुप्रियाय च दद्यात् सत्यम् सत्यम् महेश्वरी अनन्तफलमाप्नोति शिवचण्डी प्रसादतः अश्वमेधम् वाजपेयम् राजसूयाशतानि च तुष्टाश्च पितरो देवास्तथा च सर्वदेवताः दुर्गेयम् मृण्मयी ज्ञानम् रुद्रयामलपुस्तकम् मन्त्रमक्षरसञ्ज्ञानम् करोत्यपि न राधमः अत एव महेशानि किम् वक्ष्ये तव सन्निधौ तत्त्वमस्यादिवाक्येन मुक्तिमाप्नोति दुर्लभाम् इति श्रीरुद्रायमले देवीश्वरसंवादे श्रीरुद्रचण्डीस्तोत्रम्